परमात्मने नमः। अथ दशमोऽध्यायः। श्रीभगवानुवाच भूय एव महाबाहो शृणु मे परमं वचः। यदेहं क्रियमाणाय वक्ष्यामि निगतकाम्यया न मे विदुः सुरगणाः प्रभवं न महर्षयः। अहमादिर्हि देवानां महर्षीणां च सर्वशः। जो मामजमनादिं च वेत्ति लोकमहेश्वरम्। असम्मूढसमर्थेषु सर्वपापेभ्यो प्रमुच्यते। बुद्धिर्ज्ञानसम्पन्नः क्षमा सत्यं दमः शमः। सुखं दुःखं भवो भावो भयं च भयमेव च। अहिंसा समता तुष्टिः तपोदानं यशो यशः।